श्रीगुरुभ्यो नमः। हरिः ओम्। तत्र न्यायवैशेषिकदर्शनयोः परस्परसम्बन्धः इति कश्चन विषयः। यथा वयं तर्कसङ्ग्रहं पश्यामः, तत्र पदार्थविषये तर्कसङ्ग्रहकर्तारः वैशेषिकदर्शनम् आश्रयन्ति। द्रव्यगुणकर्मसामान्यविशेषसमवायभावाः इति सप्तपदार्थाः। षट्पदार्थाः सूत्रनिर्दिष्टाः, वैशेषिकसूत्रनिर्दिष्टाः, सप्तमपदार्थः भावः भाष्यनिर्दिष्टाः इति भेदः। किन्तु तदपरं प्रमाणविषये प्रमाणानि चत्वारि प्रमाणानि सन्ति। तत्र प्रत्यक्षानुमान उपमान शब्दभेदात् इति। तत्तु न्यायदर्शनानुसारेण भवति। अतः यत्र न्यायवैशेषिकदर्शनयोः समन्वयः तत्र प्रायेण पदार्थविषये वैशेषिकदर्शनं, प्रमाणविषये न्यायदर्शनमिति भेदः। अन्येष्वपि तत्र तत्र अल्पाल्पः भेदः दृश्यते। यथा तर्कभाषायाम् अस्ति, न्यायसिद्धान्तमुक्तावल्यामपि अस्ति। किन्तु तर्कसङ्ग्रहः, तर्कभाषा, न्यायसिद्धान्तमुक्तावली एते ग्रन्थाः न्यायवैशेषिकसमन्वयदृष्ट्या एव प्रतिपादयन्ति। एवं कृत्वा वैशेषिकदर्शने त्रीणि एव प्रमाणानि सन्ति, चत्वारि न सन्ति। अतः एव अत्र भेदः इति वर्तते। तदा त्रीणि वा तत्र द्वौ वा ते केचन अङ्गीकुर्वन्ति, द्वे वा प्रमाणे अङ्गीकुर्वन्ति इति। अतः तद्विषये किञ्चित् निवेदयामि। न्यायवैशेषिकदर्शनयोः साधर्म्यवैधर्म्यविषये एवं प्रमाणविषये इत्यपि। न्यायवैशेषिक साधर्म्यवैधर्म्यं यथा पश्यामः, साधर्म्यं तु आरम्भवातः, सृष्टिविषये आरम्भवातः। मया उक्तं दर्शनशास्त्रम् इति संज्ञा यस्य शास्त्रस्य अस्ति, तच्छास्त्रस्य केचन विशेषप्रतिपादनीयाः भवन्ति। तत्र दर्शनशास्त्रे अवश्यं सृष्टिविचारः भवेत्। स्वीयमतानुसारेण सृष्टिविचारः कर्तव्यः इत्यस्ति। सृष्टिविचारं विहाय दर्शनशास्त्रस्य प्रवृत्तिर्नास्ति। अतः सृष्टि कथं भवति, सृष्टेः कारणं किं, प्रक्रिया का, क्रमः कः इति अवश्यं दर्शनशास्त्रकारेण वक्तव्यं भवति। एवमेव तत्सृष्टि प्रक्रिया विषये पूर्वपक्षः कः। पूर्वपक्षः इत्युक्ते प्रतिपादिते विषये यः संशयः जायते शास्त्रदृष्ट्या, तस्य प्रथमः पक्षः, प्रथमविचारः, प्रतिपक्षत्वेन उपस्थितः विचारः पूर्वपक्षः इत्युच्यते।
यथा शब्दः तथैव अर्थः, शब्दार्थः। अनन्तरं पूर्वपक्षस्य प्रतिपादनानन्तरं पूर्वपक्षमुन्नीय ततः परं सिद्धान्तस्य प्रतिपादनं भवेत्। अतः दर्शने किं किं भवेत्? सृष्टिप्रक्रिया, सृष्टिप्रतिपादनं भवेत्, पूर्वपक्षः भवेत्, सिद्धान्तः भवेत्। न केवलम् एतावत्, अपि तु तद् परमपुरुषार्थप्राप्त्यर्थं साधनानां निर्देशः, सम्यक् प्रकारेण साधनानां निर्देशः, तद् साधनानां युक्त्या प्रमाणेनापि संस्थापनम्। एतैः साधनैः अयमर्थः साध्यते, कथं वा साध्यते इति युक्त्यापि प्रमाणेनैव, शास्त्रप्रमाणेनापि संसाधनीयं भवति। एतदपि दर्शनशास्त्रे आवश्यकं। मया किमपि उक्तं, किन्तु कथं तद् प्राप्तुं शक्नुवन्ति जनाः इति न ज्ञायते चेत् प्रयोजनं किम्? केवलं कथनमात्रेण प्रयोजनं न, तस्य प्रक्रिया अपि भवेत् इति। यथा अद्यत्वे भौतिकशास्त्रे भवति फार्मुला इति नाम भवति, एवमेव अत्रापि फार्मुला वक्तव्या, कथं केन प्रकारेण तत्प्राप्ति भवति। तत्रापि दोषाः सन्ति चेत्, यदि दोषाः भवन्ति चेत् तेषां निवारणमपि सम्यक् कर्तव्यमिति। अतः एकैकस्य विषयस्य, प्रदर्शितविषयस्य सम्यक् संस्थापनं, सम्यक् प्रतिष्ठापनं कर्तव्यं। तत्सर्वं युक्त्या प्रमाणेन अनुभवेन कर्तव्यमिति दर्शनशास्त्रे विशेषः। अतः सृष्टिः, पूर्वपक्षः, उत्तरपक्षः, साधनानि, तेषां सर्वेषां सिद्ध्यर्थं प्रमाणानाम् उन्नयनं च दर्शनशास्त्रे अवश्यं भवेदिति नियमः। एवमेव पृथक् दर्शन स्वीकारे, इदानीं सांख्यदर्शनं नाम एकं पृथक् दर्शनम् अन्येभ्यः दर्शनेभ्यः पृथक् अस्ति, भिन्नं दर्शनमस्ति इति कथने को हेतुः इत्यपि स्पष्टं वक्तव्यम्। अतः एकस्य दर्शनस्य अन्यस्मिन् दर्शने प्रवेशः कदापि मा भूदिति, तादृश प्रकारेणैव दर्शनस्य प्रणयनं कर्तव्यं भवति दर्शनकारेण। अन्यथा मया यदुच्यते तत् पूर्वमेव सर्वै ज्ञायते चेत् सिद्धसाधनता, सिद्धसाध्यता इत्यादिकं भवति। तत् पूर्वमेव सिद्धं, तदर्थं पुनः दर्शनस्य आनयने किं प्रयोजनं? पल्कुप्रयोजनेन किमपि न कर्तव्यम्। अतः निष्प्रयोजनत्वात् दर्शनं दुष्टं भवति, उक्तमेव पुनरुच्यते इति पुनरुक्तिदोषः, तथापि न कर्तव्यमिति। एतत् सर्वं दर्शनशास्त्रे भवति। अत्र किमुच्यते इत्युक्ते, न्यायवैशेषिकदर्शनयोः साधर्म्यवैधर्म्ये साधर्म्यं भवति। साधर्म्यं तु परस्परं तैः अङ्गीकृतं। विरोधः अस्ति, यत्र विभागः भवति, वैधर्म्यं भवति, तत्र भेदः वर्तते, दर्शनस्य भेदः। किन्तु यत्र वैधर्म्यं न भवति तत्र विभागोऽपि वर्तते, विभागः न वर्तते, यथा साधर्म्यं वर्तते इत्यर्थः। तत्र प्रथमम् आरम्भवादः। आरम्भवाद इत्युक्ते अस्माकं दर्शनशास्त्रेषु सृष्टिविषये आरम्भवादः, परिणामवादः, विवर्तवादः इत्यादिकमस्ति। आरम्भवादः नैयायिकवैशेषिकानां सम्मतः वादः। आरम्भवादः इत्युक्ते घटः आरभ्यते, घटः पूर्वं न आसीत्, केनापि प्रकारेण नासीत्, नूतनः घटः निर्मीयते घटकारेण।
इति आरम्भः क्रियते इत्यर्थः। परिणामवातः इति द्वितीयवातः, परिणामवातः प्रसिद्धः सर्वत्र। परिणामवातः सांख्ययोगिनां परिणामवातः, विवर्तवातः वेदान्तिनां। सांख्ययोगिनः किं वदन्ति? प्रकृतेः त्रिगुणात्मिकायाः प्रकृतेः परिणाम एव एतत् सर्वमिति। यत्किञ्चित् दृश्यते त्रिगुण परिणामः, परिणम्यते प्रकृतिः। प्रकृतेः महत्तत्वं, महतः अहङ्कारः, अहङ्कारात् पञ्चतन्मात्राः, पञ्चतन्मात्राणि, पञ्चतन्मात्रेभ्यः पञ्चभूतानि, एवम् अहङ्कारादेव एकादश इन्द्रियाणि मनसहितानि जायन्ते इति। एवं परिणम्य जायन्ते इति परिणामवातः। यदा दुग्धस्य परिणामः दधि भवति, दध्नः परिणामः किं भवति? नवनीतं भवति, नवनीतस्य परिणामः घृतं भवति। एवमेव परिणम्यते इति। परिणम्य जायते, परिणामवातः। अत्र विवर्तवादः वेदान्तिनां भवति। वेदान्तिनां अद्वैत केवलाद्वैत वेदान्तिनां विवर्तवादः नाम। विवर्तवादः विवर्तवादः इत्युक्ते सर्वं जायमानं दृश्यते, वस्तुतः न जायते, जायमानम् इव भवति इत्यर्थः। किमपि जातं न, अपि तु जातमिव दृश्यते। कार्यदृष्ट्या तु जातमेव इति, किन्तु कारणदृष्ट्या न जातं, न उत्पन्नं किमपि। यथा कश्चन रात्रौ सन्ध्यासमये अल्पप्रकाशे अथवा अल्पान्धकारे रज्जुं दृष्ट्वा तां रज्जुं सर्पत्वेन अवगच्छति, तत्र भ्रमः भवति। अयं सर्पः इति भयभीतः भवति। सर्पः मम पुरतः अस्ति इति दृष्ट्वा तथा चिन्तयित्वा सर्पज्ञानं भवति तस्य। तत्र अधिष्ठानरूपेण, आश्रयरूपेण रज्जुरेव अस्ति, सर्पः तत्र नास्ति। किन्तु सर्पत्वेन अनुभवः तस्य विद्यते। अयं सर्पः इति तस्य ज्ञानं भवति। सर्पत्वप्रकारकज्ञाने सर्पः अस्ति इत्येव भानम्। यथा मम इदं ज्ञानम्, इदं पुस्तकमिति, पुस्तकत्वप्रकारेण इदं पुस्तकज्ञानं मम अस्ति, इदं पुस्तकमिति पुस्तकत्वप्रकारेण अस्ति। किन्तु तत्रापि अयं सर्पः इत्येव ज्ञानम्। अयं सर्पः इति ज्ञाने सर्पः भवति एव, अन्यथा सर्पज्ञानं कथं भवेत्? किन्तु तत्र दोषः कः? तत्र प्रकारकत्वे विशेषणे विशेषणरूपेण सर्पः नास्ति तत्र, किन्तु रज्जुरस्ति। तो रज्जुत्वप्रकारके सर्पज्ञानं, रज्जुत्वप्रकारक इत्युक्ते अधिष्ठाने सर्पज्ञानमिति भवति तस्य। अयं भ्रमः। किन्तु सर्पः जातो वा न वा? जातः इति वक्तव्यं। कुतः? स जानाति अयं सर्पः मम पुरतः वर्तते, इदानीं मां दंशति इत्यादि भयभीतः भवति। स धावति, ततः धावति भीतः सन्। अतः सर्पज्ञानं तस्य जातमेव इति वक्तव्यम्। इदानीं विना सर्पज्ञानं कथं भवेत्? सर्पः अन्यत्र अस्ति, एवं चेत् स भीतः न भवेत्। सर्पः अन्यत्र अस्ति चेत् कस्य भीतिः कुतः? भीतिर्जाता इति कृत्वा तस्य पुरतः येन केनापि प्रकारेण तेन अङ्गीकृतः सर्पः तत्र वर्तते, स्वीकृतः सर्पः, ज्ञातः सर्पः। किन्तु वस्तुतः सर्पः तत्र नास्ति, केवलं ज्ञानेन स भीतः भवति। एवमेव अस्माभिरपि कारणम् अदृष्ट्वा, अधिष्ठानम् अज्ञात्वा
यत्किंचित् पुरतः दृश्यते तत्सर्वं सत्यमिति तथैव मन्यामहे। अयं दोषः, अयमेव विवर्तवादः। विवर्तवाद इत्युक्ते कारणस्य परिणाम कोऽपि न भवति। कारणं यत् कारणम् अधिष्ठानं तत् तथैव त्रिष्वपि कालेषु वर्तते, तस्य परिवर्तनं न जायते। अपरिवर्तितमपि कारणं कार्यरूपेण दृश्यमानं कार्यं करोति इत्यर्थः। कार्यरूपेण दृश्यमानं सत् कार्यं करोति, तावदेव। अतः विवर्तवादः इति। अत्र किं साधर्म्य वैधर्म्य विषये नैयायिकवैशेषिकयोः आरम्भवातः इति। अनन्तरमस्ति असत्कार्यवादः इति। वैशेषिकनैयायिकयोः असत्कार्यवाद साधर्म्यमस्ति, समानता अस्ति। असत्कार्यवाद इत्युक्ते कार्यस्य उत्पत्तेः पूर्वं कार्यं कथमपि नासीत्। कार्यस्य उत्पत्तेः पूर्वं कार्यं नासीदेव। कार्यं तु अनन्तरं जायते। निमित्त समवायि असमवायि आदि कारण संबंधेन, निमित्त कारणादीनां संबंधेन च कार्यम् अग्रे जायते, पुनः जायते। पूर्वं कार्यं नासीत् इति अस्य वादस्य नाम असत्कार्यः, असत्कार्यवादः इति। अत्र कः विशेषः? अस्माकं किं ज्ञानमस्ति? कार्यं पूर्वमासीद् वा न वा? किं जानन्ति भवन्तः? कथं ज्ञानमस्ति? अस्य उत्पत्तेः पूर्वम् इदमासीद् वा न वा? नासीदित्येव, सामान्येन तथैव वक्तुं शक्यते। घट उत्पत्तेः पूर्वं घटः नासीत्, किन्तु घट उत्पत्ति अनन्तरमेव अयं घटः इति ज्ञानं भवति। इत्युक्ते अयं घटः इति ज्ञानं यदा जायते तदैव तस्य उत्पत्तिः, तथैव स्वीकारः, अनुभवः। अतः घट उत्पत्तेः पूर्वं घटः नासीत्, अतः एव कुलाल प्रयत्नः सार्थकः भवति। यदि घट उत्पत्तेः पूर्वमपि घटः अस्ति चेत्, आसीत् चेत् कुलाल प्रयत्नस्य प्रयोजनं किम्? कुलालस्य व्यर्थः प्रयत्नः भवति। तथा नास्ति। इदानीं प्रयत्नेन कुलालः प्रयत्नं कृत्वा, बहुप्रयत्नं कृत्वा क्रमशः घटम् उत्पादयति इति दृश्यते। अतः किं वक्तव्यं? घट उत्पत्तेः पूर्वं घटः नासीत्, पुत्रोत्पत्तेः पूर्वं पुत्रः पुत्री वा नासीत् इत्येव वक्तव्यम्। अयं वादः असत्कार्यवादः इत्युच्यते। असत् इत्युक्ते नासीत् इति अर्थः। एवं सत्कार्यवादः अन्येषां भवति। सांख्य योग वेदान्तिनां सत्कार्यवादः, येषां तु वैशेषिकनैयायिकानाम् असत्कार्यवादः। तत्र भेदः इति वर्तते। असत्कार्यवादः नैयायिकवैशेषिकानां, सत्कार्यवादः सांख्ययोगवेदान्तिनाम्, असत्कारणवादः बौद्धानां, सदसत्कार्यवादः, सदसत्कार्यवादः, सदपि अस्ति असदपि अस्ति, सदसत्कार्यवादः जैनानां भाट्टमीमांसकानां च इति दर्शनशास्त्रेषु वादाः दृश्यन्ते। एतत् सर्वं सृष्टिविषये, कथं सृष्टिर्भवति इति सृष्टिविषये। अस्तु, अनयोस्तु नैयायिकवैशेषिकयोः असत्कार्यवादः इति साधर्म्यं वर्तते। अनन्तरं गुणगुणिभेदवादः, गुणस्य गुणिनश्च भेदः वर्तते इत्ययं वादः गुणगुणिभेदवादः वैशेषिकनैयायिकानाम् अस्ति।
अयं कथं भवति यथा नीलः घटः पीतं वस्त्रम् अस्य को अर्थः नीलत्वविशिष्टो अयं घटः दृश्यमानोऽयं घटः नीलत्वविशिष्टः इति ज्ञानं भवति सर्वेषाम् अस्माकं स एव अनुभवः किन्तु प्रश्नः नीलत्वविशिष्टः इत्युक्ते नीलवर्णः घटात् भिन्नो वा अभिन्नो वा इति किं ज्ञायते भिन्नो वा अभिन्नो वा अभिन्नः भिन्नः एकं पक्षं स्वीकुर्वन्तु भिन्नो वा अभिन्नो वा नीलत्वविशिष्ट नीलघटः इति वदामः नीलः घटः नीलवर्णः तत्र दृश्यते नीलत्वविशिष्टघटः इति स नीलवर्णः घटाद् भिन्नः पृथक् वा अथवा घटः एव वा इति भिन्न एव इति वक्तव्यं कुतः अत्र कारणं किम् घटः इति अयं पदार्थः द्रव्यत्वेन ज्ञायते यतैः घटः द्रव्यमस्ति पार्थिवः घटः स द्रव्यरूपेण वर्तते तद् द्रव्यमेव भवति नीलः इति प्रसिद्धः गुणः रूपगुणः नीलवर्णः अतः नीलवर्णः घटः इति भवितुं न अर्हति घटः द्रव्यमस्ति नीलवर्णः गुणः इति ज्ञातः अतः अनयोः भेदः सिद्ध्यति किन्तु एते भेदवादिनः किन्तु केचन अभेदवादिनः अपि ते किं वदन्ति एते वेदान्तिनः अन्येपि एवं वदन्ति नीलः इति वर्णः इदानीं नीलः वर्णः अत्र दृश्यते तत्र द्रव्यमपि अस्ति वस्त्रमपि अस्ति वस्त्रं विहाय अहं तु मम वस्त्रं गृह्णामि भवान् भवतः नीलगुणं गृह्णन्तु शक्यते वा न शक्यते यत्र यत्र द्रव्यं भवति तत्रैव गुणस्य उपस्थितिः गुणस्य पृथक् ज्ञानं कस्यापि न भवति यथा गोमहिषयोः पृथक् ज्ञानम् अस्माकं स्पष्टमस्ति तथा नीलवर्णस्य वा अन्यस्य कस्यापि वर्णस्य द्रव्यं विहाय अस्तित्वं न ज्ञायते यदि वस्तुतः गुणः द्रव्याद् पृथक् भवेत् चेत् द्रव्यं विहाय स्थातव्यं तेन गुणेन अन्यथा तस्य पृथक्त्वनिश्चयेन किं प्रयोजनं प्रयोजनं किमपि नास्ति पृथक् ग्रहीतुं न शक्नोमि चेत् पृथक् कृत्य किं प्रयोजनं मास्तु तद् पृथक् इत्येव वदामि अतः एते अभिन्नवादिनः गुणगुणिनोः अभिन्नवादिनः अभेदम् इच्छन्ति एते वादिनः सन्ति केचन किन्तु एते तु नैयायिकवैशेषिकयोः पक्षे गुणगुणिनोः भेदवादः तिष्ठति तदेव साधर्म्यमस्ति अनन्तरं परदप्रमाणवादः अयमपि वादः अस्ति परदप्रमाण स्वदप्रमाणं परदप्रमाणम् इति अस्ति स्वदप्रमाणम् इत्युक्ते याभिः सामग्रिभिः वस्तुनः ज्ञानं भवति ताभिरेव तस्य ज्ञानस्य प्रामाण्यमपि सिद्ध्यति इदानीं ज्ञानम् अन्यत् तस्मिन् प्रामाण्यम् अन्यत् इति ज्ञातव्यं प्रामाण्यम् इत्युक्ते प्रूफ्ड नॉलेज वैलिड proof the knowledge which is proved by valid proof तदेव प्रामाण्यम् इति भवति मम न्यायशास्त्रज्ञानमस्ति तत्र प्रामाण्यम् अस्ति वा न वा इति कथं ज्ञातुं शक्यते यदि
गुरोः सकाशात् गुरुपरम्परया विधिवत् मम अध्ययनम् अभवत् तर्हि मम ज्ञानं प्रामाण्यमिति अन्यैरुच्यते। अस्य ज्ञानं प्रामाण्यमस्ति, कुतः अस्य अध्ययनम् एवमस्ति इत्यादि। अथवा तत् प्रामाण्यसिद्ध्यर्थं किं प्रदर्शितव्यं? सर्टिफिकेट् प्रदर्शितं। मम सकाशे सर्टिफिकेट् नास्ति, यदि भवन्तः पृच्छन्ति चेत् अहं सर्टिफिकेट् विना एव विचरामि। अतः सर्टिफिकेट् प्रदर्शनं किमर्थं भवति? सर्टिफिकेट् इत्युक्ते प्रामाणीकरणमेव, प्रमाणपत्रमित्येव वदामः। मम ज्ञानस्य प्रमाणं किम्? इदमस्ति इति प्रदर्शयामः। किन्तु तं प्रति यदि कश्चन पृच्छेत्, न्यायशास्त्रम् अधिकृत्य होरापर्यन्तं किञ्चित् वदतु इति, किमपि वदितुं न शक्नोति सः। कुतः? तस्य प्रामाण्यं तु सर्टिफिकेट् मध्ये अस्ति, मुखे नास्ति। मुखे नास्ति, बुद्धौ अपि नास्ति, सर्टिफिकेट् मध्ये अस्ति, तेन प्रमाणीकृतः। तद् कार्यमपि प्राप्नोति, सर्वं तस्य सिद्ध्यति। अस्माकं तु तथा नास्ति। कस्मिन् विषये ज्ञानमस्ति चेत् वैदिकपरम्परा एवमस्ति। वेदस्य मम ज्ञानमस्ति, अस्यां शाखायाम् अधीतोऽहम् अनुजानः इत्युक्ते वेदपाठः कर्तव्यः भवति, कण्ठस्थः। केवलं वदनेन कथनेन न भवति कार्यं। तत्र प्रामाण्यं सर्टिफिकेट् अपि न लभ्यते। अतः अस्माकं सकाशे तथा नास्ति। किन्तु एतद् प्रमाणविषये प्रामाण्यम् अन्यदस्ति, ज्ञानम् अन्यदस्ति इति ज्ञात्वापि प्रमाणीकरणीयं भवति। मम ज्ञानं प्रमाणं भवति वा न वा इति प्रमाणीकरणीयं भवति। तत्र अयं विशेषः, श्रद्धया शृण्वन्तु। तत्र भेदः कः इत्युक्ते, याभिः अयमेव विभागः, याभिः सामग्रीभिः ज्ञानम् अभवत्, इदं पुस्तकम् इति ज्ञानम् अभवत् मम। तत्र सामग्र्यः काः सन्ति? पुरतः पुस्तकं विषयत्वेन अस्ति, मम चक्षुः प्रमाणमिति वदामः। चक्षुप्रमाणेन मनः अपि तत्र अस्ति, प्रकाशादिकं सर्वं सहायक कारणं सर्वमस्ति। तत् सर्वं मिलित्वा मम इदं पुस्तकमिति ज्ञानम् अभवत्। तद् सत्यं वा असत्यं वा? सत्यमिति चिन्तयामः। पुस्तकज्ञानम् अभवत्, पुस्तकमेव इति चिन्तयामः इत्यतः अनुभवः कः? पुस्तकमेव इदं। तत्र मम संशयः न जातः। यदि संशयः जायते चेत् तत्र अप्रमा भवति। किन्तु संशयः नास्ति चेत् प्रमैव, मम इदं ज्ञानं प्रमैव इति। सामान्यप्रक्रिया तु इदमस्ति। इयं प्रक्रिया तैः न अङ्गीक्रियते, परदप्रमाणवादी। अत्र याः सामग्र्यः सन्ति, तद् सामग्रीणां सम्बन्धेन तत्र ज्ञानं यद् ज्ञातं, संयुक्तज्ञानं यद् जातं, तद् समीचीनमेव, सम्यक् ज्ञानमेव वर्तते, सन्देहास्पदं नास्ति इति चेत् तद् सम्यक् ज्ञानमेव इति। किन्तु यदि एवं निश्चीयते चेत् सत् स्वतःप्रमाणम् इत्युच्यते। सामान्येन अत्र वादः प्रवर्तते, किन्तु सामान्येन एवम् अस्ति। स्वतःप्रमाणं येन ज्ञानं भवति, तेनैव करणेन तस्य प्रामाण्यमपि सिद्ध्यते चेत् स्वतःप्रमाणम् अहम् अनुभवामि इति अहं जानामि। किन्तु परदप्रमाणे तु तथा न। परदप्रमाणे इदं पुस्तकमिति ज्ञात्वा पुनः प्रमाणान्तरेण ज्ञात्वा अनन्तरं प्रमाणान्तरेण तस्य प्रामाण्यं स्थापितव्यं भवति। पुनः प्रामाण्य संस्थापनं, पुनः वादेन स्थापनं भवति, अथवा अन्येन प्रमाणेन भवति। नैयायिकैः एवमुच्यते, नैयायिकवैशेषिकैः किमुच्यते इत्युक्ते, इदं पुस्तकम् इति एतावत् ज्ञानेन भवतः पुस्तकज्ञाने प्रामाण्यं न आयाति। किं कर्तव्यम्? अनुमानेन इदं पुस्तकमेव इति पुनः प्रयोगः कर्तव्यः।
अतः प्रमाणान्तरस्य आवश्यकता अस्ति। इदं पुस्तकमिति ज्ञानं तु सामान्यमेव स्वतःप्रमाणवादिनां परतप्रमाणवादिनां, किन्तु ततः अधिकमेवं प्रयुज्यते, एकमन्यं प्रमाणं प्रयुज्यते, अनुमानं नाम प्रमाणं प्रयुज्यते। किमुच्यते नैयायिकैः? प्रत्यक्षे अस्माकं विश्वासः नास्ति, अयं दोषः। कुतः इत्युक्ते रज्जुं दृष्ट्वा अयं सर्पः इति ज्ञानमपि तत्र अभवत्, मरीचिकां दृष्ट्वा जलमिति ज्ञानमपि अभवत्। तत्र एतादृशं ज्ञानं भवति, तत्सर्वं प्रामाण्यं न भवति इति दोषः। अतः ज्ञाने कः विश्वासः? प्रत्यक्षज्ञाने विश्वासः नास्ति अस्माकम्। अतः किं कर्तव्यं? प्रत्यक्षज्ञान अनन्तरमपि प्रामाण्यसिद्ध्यर्थम् अनुमानस्य वा अन्यस्य वा सहायः स्वीकरणीयः इति। इत्युक्ते इदं पुस्तकमिति ज्ञानं मम, पुस्तके के गुणाः भवितुमर्हन्ति? पुस्तके गुणाः के पुस्तकं किं? पार्थिवमेकं वस्तु, पृथिव्याः परिणामी एकं वस्तु वर्तते, भौतिकं वस्तु वर्तते पुस्तकमिति। तत्र पृथिवी संबंधी गुणाः, पृथिवी गुणा विशेषगुणः कः? गन्धः। रूपादिषु गन्धः पृथिव्याः विशेषगुणः, स गन्धः तत्र वर्तते। तदैव स्पर्शोऽपि भवति, रसोऽपि एवं तदपि भवति, रूपमपि भवति। तो रूप रस गंध स्पर्श एतत् सर्वं पृथिव्यां भवति। एतत् सर्वम् अत्रापि भवेत्। यदि भवति चेत् तद् प्रामाण्यम्। अतः किं कर्तव्यं? पुस्तकज्ञानं, पुस्तकप्रमा यज्जाता सा प्रमा प्रमैव। कुतः? पार्थिवत्वात् पुस्तकस्य। अत्र पार्थिवगुणाः लभ्यन्ते इति। अतः पुस्तकं दृष्ट्वा, प्रथमं दृष्ट्वा अनन्तरं गन्धनमपि कर्तव्यं। गन्धः अस्ति वा न वा इति द्रष्टव्यम्। अनन्तरं रसः अस्ति वा इत्यपि द्रष्टव्यम्। एतत् सर्वं दृष्ट्वा सर्वमस्ति चेत् तत् स्वीक्रियते इति। तत् सामान्येन उच्यते अन्येन प्रमाणेन इति परतप्रमाणवादः। तो एतैः सर्वस्यापि परतप्रमाणत्वम् इच्छन्ति। तत्र परतप्रमाणवादः तु सम्यक् अस्ति यदि आवश्यकता भवति चेत्, किन्तु सर्वं ज्ञानं परतप्रमाणतः एव भवति इति। अत्र साधनाविषये अन्यविषये भेदः वर्तते, किन्तु तथा एव तैः न्यायवैशेषिकैः अङ्गीक्रियते। एवं देहादि अतिरिक्त आत्मवादः न्यायवैशेषिकयोः अस्ति। देहादि अतिरिक्त आत्मवादः, देहादिभ्यः आत्मा भिन्नः इति अग्रे पश्यामः। आत्मलिङ्गनिर्णये सूत्रे एव पश्यामः। देहादिभ्यः अतिरिक्तः पृथक् आत्मा अस्ति। ईश्वरवादः अनयोः साधर्म्यं वर्तते, ईश्वरम् अङ्गीकुर्वन्ति। एवं मनो अणुवादः, मनसः परिमाणकः अणुपरिमाणं मनः, अतः मनो अणुवादः। एवं वेद पौरुषेयवादः, पौरुषेय अपौरुषेय विषये एतावत् ज्ञातव्यम्। अत्र पुरुषः इत्युक्ते ईश्वरः इत्यर्थः। पौरुषेय इत्युक्ते सामान्य लौकिकाः न, ईश्वरः पुरुषः। अतः वेद पौरुषेयवाद इत्युक्ते ईश्वर निर्मितः वेदः इत्यर्थः यदेषः। अस्माकं तु ईश्वरेणापि न निर्मीयते वेदः अपौरुषेयवादे, किन्तु कथं भवति? ईश्वरोऽपि पूर्वतनवेदं, पूर्वं स्थितमेव सिद्धमेव वेदं पुनः प्रकटीकरोति इत्यर्थः। यथा पूर्वमकल्पयत् इति अस्ति श्रुतिः। यथा पूर्वं यथा आसीत् तदेव। अस्य महदो भूतस्य निश्वसितमेतदृग्वेदः यजुर्वेदो सामवेदो अथर्ववेदः इत्यस्ति। अतः
अस्य महतो भूतस्य ईश्वरस्य, अत्र महान् भूतः अत्र ईश्वरः, ईश्वरस्य निश्वासवत्, यथा अस्माकं निश्वासः अनायासेन भवति एवमेव निश्वासवत् प्रकटितो अयं ऋग्वेदः, यजुर्वेदः, सामवेदः, अथर्ववेदः इत्यादि तत्र श्रुतिरस्ति। अतः ईश्वर माध्यमेन भवति वेदस्य उत्पत्तिः, तथापि ईश्वरेण न उत्पाद्यते वेदः, न जनयते। ईश्वर जनयिता नास्ति, प्रकटीकर्ता अस्ति इत्य, अतः अपौरुषेयत्वं तथा अस्ति। अपौरुषेय विषये मीमांसा दर्शनस्य प्रथमाध्यायस्य प्रथमपादे द्रष्टव्यम्। यदि अपौरुषेय विषये ज्ञातुमिच्छन्ति भवन्तः, पूर्वपक्ष उत्तरपक्षाः तत्र बहुधा विस्तरेण उक्ताः, अस्माभिः पूर्वमेव अत्र तत्सर्वं चर्चितमेव। एते तु नैयायिकवैशेषिकानां तु वेदे पौरुषेयवातः, वेदपौरुषेयवाद ईश्वररूपेण पौरुषेयवातः इति। एवमपि ज्ञानपरता प्रामाण्यविषये एतत् सर्वं साधर्म्यं वर्तते, मुख्यसाधर्म्यविषये एतत् सर्वम् अस्ति। इदानीं वैधर्म्यं पश्यामः। कुतः एतद् विभाज्यते इत्युक्ते, तर्कसङ्ग्रहादीनाम् अध्ययनकाले एतत् सर्वं ज्ञातुं न शक्नुवन्ति। वयं वैशेषिकदर्शनस्य अध्ययनं कुर्मो वा न्यायदर्शनस्य अध्ययनं कुर्मो वा इति स्पष्टता न वर्तते। अतः अत्र यदा न्यायदर्शनस्य अध्ययनं कुर्मः तथा तर्कसङ्ग्रहादिभ्यः कश्चन भेदः अपि दृश्येत। पुनः तत्र संशयः जायते, तर्कसङ्ग्रहे तु एवम् उक्तम्, अत्र तदा नास्ति, तद् नास्ति इति, तद् कथं भवति इति प्रश्नः जायेत। अतः एव मया किञ्चित् साधर्म्यवैधर्म्यविषये उक्तम्। इदानीं वैधर्म्यं पश्यामः। वैधर्म्यं किमिति प्रमाणे वैधर्म्यमस्ति, प्रमाणविषये। नैयायिकाः चतुर्विध प्रमाणानि अङ्गीकुर्वन्ति। प्रत्यक्ष अनुमान उपमान शब्दभेदेन चतुर्विधं प्रमाणं भवति। किन्तु वैशेषिकाः तेषां प्राचीनाः प्रमाणद्वयम् अङ्गीकुर्वन्ति, केचन तेषां मध्ये त्रयमपि अङ्गीकुर्वन्ति इति वैशेषिकाणां भेदः एवमस्ति। पदार्थविषये, अनन्तरं पदार्थविषये वैशेषिकानां सप्तपदार्थाः, षट्पदार्थाः सूत्रोक्ताः, एकः पदार्थः भाष्योक्तः अभावपदार्थः, एवं सप्तपदार्थाः सन्ति वैशेषिकदर्शने। किन्तु अत्र 16 पदार्थाः सन्ति। महान् भेदः स्पष्टः। अनन्तरं अपवर्गविषये, अपवर्गः इत्युक्ते मोक्षविषये अपि कश्चन भेदः वर्तते। आत्यन्तिक दुःखोच्छेदः, आत्यन्तिक दुःख उच्छेदः अपवर्गः मोक्षः इति नैयायिकाः। इदानीं सूत्रं पश्यामः अनन्तरमेव। आत्यन्तिक दुःख उच्छेदः, यदा पूर्वं मया उक्तं प्रातःकाले तदैव। किन्तु वैशेषिकाः किं वदन्ति, आत्मनः अशेष विशेष गुण उच्छेदः मोक्षः इति। अयं भेदः। कः भेदः इत्युक्ते आत्यन्तिक दुःख निवृत्तिर्मोक्षः इति नैयायिकानां मतं। किन्तु वैशेषिकाः किं वदन्ति, तथा न। आत्मनः सम्बन्धः गुणैः जातः, तेषां गुणानाम् आत्मनश्च सम्बन्धविच्छेदे सति आत्मनः मोक्षः। यावत् सम्बन्धः भवति तावत् मोक्ष न लभ्यते। अतः आत्मनो अशेष विशेष गुण उच्छेदः। आत्मनः गुणाः के सन्ति? सुख दुःख बुद्धि इच्छा द्वेष प्रयत्न धर्म अधर्म संस्काराः। भावना नाम संस्कारः। एवं गुणाः, विशेषगुणाः सन्ति। येषां गुणानां विच्छेदः यदा जायते तथैव तस्य आत्मनः मोक्षमिति वदन्ति के? वैशेषिकाः। अयं भेदः, यद्यपि सूक्ष्मः भेदः,
किन्तु भेदः अस्ति एव। यत्र दुःखनिवृत्ति सुख दुःख बुद्धि इच्छा प्रयत्न एतेषां सर्वेषां निवृत्तिरति, केवलं दुःखनिवृत्त्या मोक्षः न इत्यपि तेषाम् अभिप्रायः। नैयायिकाः वदन्ति दुःखनिवृत्त्या एव मोक्षः इति, किन्तु तथा नैयायिकाः ज्ञानं त्यक्तुं न इच्छन्ति। तस्य तेषाम् अभिमानः तत्र महान् वर्तते ज्ञाने। वयं तु ज्ञानिनः बुद्धिमन्तः, बुद्धिं कथं त्यजामः, बुद्धिं त्यक्त्वा किं मोक्षं प्राप्स्यामः इति, तथा ते तथा न कुर्वन्ति। अतः आत्यन्तिकदुःखनिवृत्तिरेव मोक्षः। अन्ततः फलं तदेव भवति, दुःखनिवृत्तिरेव भवति, किन्तु वादे वादे प्रभेदः इति एवमस्ति। अस्तु, एवमस्ति। अनन्तरं पाककार्ये अयं विशेषः। पाकगुणाः इति पार्थिवगुणाः पाकगुणाः भवन्ति। पाकगुणाः इत्युक्ते गुणानां परमाणोः आरभ्य एव परिवर्तनं भवति इत्यर्थः। पार्थिवगुणेषु पाकगुणाः इति, तत्र पाकगुणविषये नैयायिकानां पिठरपाकवादः। अयं भौतिकशास्त्रे अपि अयं वादः वर्तते, पिठरपाकवादः। पिठर इत्युक्ते घटः, घटादिपदार्थः पिठर इत्युच्यते। घटं, भवनम्, अत्र आसन्तिका इत्यादिकं सर्वं पिठरः इति निर्मितः इत्यर्थः। पिठरपाकवादः केषां? नैयायिकानां। वैशेषिकानां तु पीलुपाकवादः। पीलु इत्युक्ते परमाणु इत्यर्थः। पीलु परमाणु। अस्य भेदः कः किञ्चिदिव विवृणोमि। पिठरः इति घटः निर्माणकाले प्रथमं घटस्य रूपं किं भवति? कृष्णवर्णः भवति। सामान्येन मृत्तिकायाः यः वर्णः कृष्णवर्णः इति सामान्येन भवति। तदैव तस्य स्पर्शं किं भवति? स्पर्शगुणः कथं वर्तते? मृदुस्पर्शः इति वर्तते। संयोगोऽपि कठिनसंयोगः नास्ति, शिथिलसंयोगः। शिथिलसंयोगः इत्युक्ते तस्य विघटनं झटिति भवति इत्यर्थः। अपक्वः घटः, इदानीं निर्मीयमाणः घटः। तत्र वर्णः अन्यः, संयोगः अन्यः, स्पर्शः अन्यः, गन्धोऽपि अन्यः, उपयोगोऽपि अन्यः इत्यादि सर्वं चिन्तयन्तु। गुणान् अधिकृत्य एव अत्र वक्तव्यम्, एतावदेव अलं भवति। अनन्तरं किं भवति? अस्य तं घटं भट्टिकायां प्रवेशयति। भट्टिका इति जानि वा? तत्र किं भवति आङ्ग्लभाषायां? ओवन्, न ओवन्। तद् मध्ये निवेशयति। अनन्तरम् उष्णेन घटः पक्वः घटः जायते। पक्वः घटः जायते। अत्र पचति काले कथं पचनं भवति इति विषयः। गुणानां परिवर्तनं जातं। गुणानां परिवर्तनं परमाणुषु जातं वा अथवा पिठरे घटे एव जातं वा इति प्रश्नः। एते नैयायिकाः वदन्ति तत्र परमाणुपर्यन्तं न गन्तव्यम्, आवश्यकता नास्ति, पिठरे एव अत्रैव तस्य परिणामः जातः इति स्वीकुर्वन्तु। परमाणुपर्यन्तं किमर्थं गन्तव्यं? परमाणुपर्यन्तं गम्यते चेत् ततः घटात् पूर्वं चतुरणवः भवन्ति, अनन्तरं त्रस्रेणु, पुनः द्व्यणु, अनन्तरं परमाणु इति भवति। एतत् सर्वं बहु दूरं गन्तव्यं भवति। अतः तावद् मास्तु, पिठरे एव परिणामः इति। किन्तु वैशेषिकाः वदन्ति तथा न। अस्य घटस्य ये परमाणवः सन्ति परमाणुषु एव गुणपरिवर्तनं जायते। विलक्षणः
अग्निसंयोगः विलक्षण अग्निसंयोगः पाकः इत्युच्यते। तेषां परिभाषा अस्ति नैयायिकानां। पाकः कः? विलक्षण अग्निसंयोगः इति। अस्माकं भोजनादिपाकः सर्वमेव तदैव भवति, विलक्षण अग्निसंयोगेन भवति। अनन्तरं विलक्षण अग्निसंयोगः अथवा विलक्षण उष्णसंयोगः पाकः इत्यस्तु तत्र परमाणुषु एव प्रथमं परिवर्तनं जायते। गुणानां परिवर्तनं पाकः तत्र भवति। अनन्तरं प्रथमं परमाणुषु, अनन्तरं द्व्यणुकयोः, अनन्तरं त्रस्रेणुषु, चतुरणुषु, फिर महति एवं घटरूपेण परिणम्यते। एकैकस्य परिणामं मूलतः एव भवति इति पीलुपाकवादः इत्यस्ति। अतः पिठरपाकवादः नैयायिकानां, पीलुपाकवादः वैशेषिकाणाम्। एतत् सर्वं वैधर्म्यत्वेन वक्तुं शक्यते। अन्येपि सन्ति केचन विषयाः, तत्सर्वम् अग्रे यथा चिन्तयामः तथा पश्यामः। एतावत् पर्यन्तं किञ्चित् चिन्तितम्। इतः परं यदि प्रश्नाः भवन्ति चेत् तान् श्रुत्वा समाधानं कृत्वा अग्रे सूत्रे प्रविशामः। यदि प्रश्नाः भवन्ति चेत् पृच्छन्तु। सत्यं सत्यं अस्तु, सम्यक् पृष्टः। कुतः इत्युक्ते सुखं मे भूयात् इत्येव आशास्महे मूलतः। दुःखं मे भूयात् इति कस्यापि आशा नास्ति। तथा कोऽपि न चिन्तयति दुःखं मे भूयात् इति। प्रातःकाले उत्थाय प्रथमं किं वदति? प्रतिदिनं निरन्तरं दुःखं मे भूयात् इति कस्यापि चिन्तनं नास्ति इत्येव दृश्यते लोके। तत्र प्रश्नः कः? यदि एवं सुखं मे भूयात् इत्येव अस्ति, ततः दुःखे प्रवृत्तिर्दृश्यते खलु? सुखप्राप्त्यर्थं सः किं करोति? धावनं करोति, तदपि दुःखाय भवति, क्लेशः भवति पादयोः। अनन्तरम् अद्यत्वे कुम्भमेलां प्रति गच्छन्ति जनाः। तत्रापि गत्वा दुःखमेव अनुभवन्ति। कष्टं, सर्वत्र शयनाय स्थानं न लभ्यते, भोजनं न लभ्यते इत्यादि सर्वं भवति। एतत् सर्वं कथं भवति इति। अत्र महत् सुखप्राप्त्यर्थं किञ्चित् कष्टं स्वीकुर्मः। यतः तदेव पूर्वं मया उक्तं, सरलतया अनायासेन प्राप्यते चेत् तदेव अङ्गीकुर्मः। किन्तु अनायासेन न लभ्यते इति स्थितिरस्ति, तदैव किञ्चिदिव आयासं स्वीकृत्य, दुःखं स्वीकृत्य पुनः महत् सुखाय प्रवर्तते। इयं स्थितिः। अतः बहुषु कार्येषु सुखभ्रमेण प्रवृत्तिरस्ति। अत्र सुखं लभ्यते इति भ्रमेण प्रवृत्तिः। वस्तुतः तत्र सुखं नास्ति, दुःखमेव अस्ति। परिणामे दुःखमिव सुखमिव न भवति। किन्तु तथापि सुखं लभ्यते इति उपसृत्य, इतस्ततः अड्वर्टैस्मेण्ट् श्रुत्वा ततः प्रवर्तते। अयं दोषः अस्ति। तत्र विवेकाभावात्
सुख दुःखकार्येषु सुखबुद्धिः इत्यस्ति, अग्रे आगच्छति। मिथ्याज्ञानमिति तत्र दुःखकार्येषु दुःखकारणेषु तत्र सुखबुद्धिः भवति, तेन प्रवर्तते लोकः। अयमेकः विषयः। द्वितीयविषयः कः? एकस्य यत् सुखं भवति तद् सर्वेषां सुखं भवति इति न। एकस्य यस्मिन् पदार्थे सुखबुद्धिः सः सर्वेषाम् अस्ति इति कुत्रापि न दृश्यते। अतः अहं यद् अहं यं पदार्थं सुखरूपं सुखसाधनम् इति चिन्तयामि, सैव पदार्थः अन्यस्मै अपि सुखाय भवति इति कदापि न वर्तते। अतः कदाचित् मम यद् दुःखकारणं तद् अन्यस्य सुखकारणमपि भवेत्। सर्वं दुःखं विवेकिनः इत्युक्तम्। विवेकिनः एव तादृशी स्थितिर्भवति सर्वं दुःखम् इति, किन्तु अन्येषां सामान्यजनानां तथा नास्ति। सुखबुद्धिरस्ति। सुखं लभ्यते वा न वा लभ्यते, किञ्चित् कालं लभ्यते वा अल्पं लभ्यते अल्पतरं लभ्यते इति वा न जानीमः, किन्तु सुखबुद्धिरस्ति। एतावता एव तत्र प्रवृत्तिर्भवेत्। सुखबुद्धिरेव वस्तुतः प्रवृत्ते कारणं, दुःखबुद्धिर्न। किन्तु तद् सुखबुद्धिः प्रमुखतया वर्तते। अनन्तरं तद् प्राप्त्यर्थं दुःखस्यापि सहनं कुर्मः, किञ्चित् सोढुं शक्नुमः, यतः अग्रे परिणामे सुखं भवति इति चिन्तया। एवमेव भवति लोकानां स्थितिः। कष्टं तत्तु कारुण्यात् भवति, किन्तु वस्तुतः अन्ते तु तस्मिन् कार्येऽपि तेषाम् अन्तः सुखं जायते। इत्युक्ते मम तद् कार्यं इष्टाय न भवति चेत्, मम इष्टं न भवति चेत् कथमपि न करोम्येव। परस्मै प्रयोजनाय भवति बाह्यदृष्ट्या तु परस्मै प्रयोजनाय भवति, किन्तु सूक्ष्मदृष्ट्या मम तत्र आनन्दः वर्तते। तस्मिन् विषये तत् कार्ये मम आनन्दः जायते, तृप्तिर्जायते, सन्तुष्टिः जायते। अतः तत् कार्यमहं करोमि इति। आत्मनस्तु कामाय सर्वं प्रियं भवति इति एकं वाक्यमस्ति बृहदारण्यकोपनिषदि। इदानीम् अध्यापनं वा लेखनादिकार्यं वा गुरवः आचार्याः कारुण्य अधिरेकात् कुर्वन्ति। वस्तुतः ते अस्मद्दृष्ट्यापि अधिकं कष्टम् अनुभवन्ति, बहु क्लेशम् अनुभवन्ति, वार्धक्याद् वा शरीर रोगाद् वा कारणाद् वा एतत् सर्वं किमपि अस्तु, किन्तु तत्सर्वं किमर्थं कुर्वन्ति? तेषां कारुण्य आधिक्यात् तद् कारुण्यभावनिवृत्त्यर्थं यदि ते न कार्यं कुर्वन्ति चेत्, न प्रवर्तयन्ति चेत् तेषाम् अन्तः सुखं न लभते। अतः कारुण्य उद्वेगात् अधिककारुण्यात् ते प्रवर्तन्ते। प्रवृत्तिं कृत्वा तत्र कार्यं कृत्वा ते अन्तः सुखम् अनुभवन्ति, तृप्तिम् अनुभवन्ति। मम अत्र सन्तुष्टिः जाता इति। एवम् अन्येषाम् उपकारेण वस्तुतः तेषामेव आनन्दः अस्ति। आनन्दं विना सुखं विना कोऽपि न प्रवर्तते इति एव अयं सारः। अन्य कोऽपि प्रश्नः?
यदि संस्कृतभाषया न शक्यते चेत् आङ्ग्लभाषया, हिन्दीभाषया, मलयाळभाषया, तमिळ्भाषया किञ्चित् किञ्चित् वक्तुं शक्यते। जानामि। न न न अस्मिन् जगति भवति। आचार्याः अत्रैव भवन्ति, तत्र गत्वा आचार्यत्वं न लभन्ते। अन्ये पृच्छन्ति चेत् पृच्छन्तु नाम, कोऽपि न पृच्छति इत्यतः भवतः अवकाशः अस्ति। सर्वेषाम् उपकाराय भवति, तदा मया उक्तम्। परिणामः सत्यम्। न परिणमते इति दृश्यते। यथा कारणं तथैव अस्ति। यथा दृष्टान्तः तत्र उपादीयते, रज्जुसर्पादि दृष्टान्त उपादीयते। प्रथमं तद् दृष्ट्वा अनन्तरं दृष्टान्तान्तरमपि पश्यामः। रज्जुसर्पदृष्टान्ते कार्यं वस्तुतः न ज्ञातम् इति अस्माकम् अनुभवः। कदा स अनुभवः? ज्ञानानन्तरम्। अधिष्ठानस्य रज्जोः ज्ञान अनन्तरं भवति। अहो मया तु अत्र भ्रमितः, अहं भ्रमितः एव, तत्र वस्तुतः सर्पस्य अस्तित्वमेव नास्ति, नासीत् इति स जानाति। किन्तु सर्पदर्शनकाले भयम् अनुभवन् किं जानाति? सर्पः तत्र अस्ति एव इति जानाति। अतः नैयायिकदृष्ट्यापि नैयायिकाः ज्ञानमेव पदार्थस्य स्वरूपम् इच्छन्ति। यथा अयं पुस्तकम्, इदं पुस्तकम् इति ज्ञानमस्ति चेत् इदं ज्ञानं सत्यमेव इति वदन्ति। इदं पुस्तकत्वेन जानामि, अतः पुस्तकज्ञानमस्ति। अस्य पृष्ठत्वेन ज्ञानं नास्ति, अतः पुस्तकमेव अस्ति। कागजत्वेन ज्ञानं नास्ति, अतः पुस्तकज्ञानमेव इत्यादि तेषां प्रक्रिया। यद् ज्ञानं जायते तदेव पदार्थः वस्तुज्ञानमिति व्यवसायिज्ञानम्, अनुव्यवसायिज्ञानम् इत्यादिकं ते वदन्ति। अतः अत्रापि किं वक्तव्यम्? अयं सर्पः इति तस्मिन् काले तस्य ज्ञानम् अभवत् इति कारणतः तत्र सर्पस्य बुद्धिः तस्य आसीत्, ज्ञानमेव आसीत् इति वक्तव्यम्। तस्मिन् काले तद् तस्मिन् कालखण्डे एवमस्ति। तद् कालखण्डात् परम् अन्येषां सहायेन स तत्र ज्ञातवान् अत्र सर्पः नास्ति, वस्तुतः रज्जुरेव अस्ति इति प्रकाशेन ज्ञातवान्। तस्मिन् काले तत् पूर्वज्ञानं गतम्। अतः अधिष्ठानज्ञानेन तस्य पूर्वज्ञानस्य निवृत्तिः अथवा पूर्ववस्तुनः एव निवृत्तिः भवति। अत्र वस्तु ज्ञानम् एकं कृत्वा एकीकृत्य वदामः। वस्तुनः ज्ञानं वस्तुरेव इति, कार्यं तु भवति एव, भयादिकं दृश्यते इत्यतः तत्र अस्ति इत्येव वक्तव्यं खलु। अतः पूर्वं यद् ज्ञानमासीत् तद् ज्ञानम् उत्पन्नमासीत्, इदानीं तद् ज्ञानं नष्टं भवति। अतः अधिष्ठानज्ञानमेव तत्र अस्ति सत्यरूपेण। इदानीम् अधिष्ठानस्य कार्यस्य सर्पस्य च कः सम्बन्धः? सारूप्यादि सम्बन्धः वर्तते, किन्तु वस्तुतः अधिष्ठानाद् रज्जोः तत्र सर्पस्य उत्पत्तिर्जाता वा न वा? सर्पस्य उत्पत्तिर्कदापि न जाता, त्रिषु अपि कालेषु न जाता। रज्जुः रज्जुरेव अस्ति अधिष्ठानरूपेण, अपरिवर्तितम् अधिष्ठानं वर्तते। अतः अधिष्ठानं विना तस्य उत्पत्तिर्न भवति, किन्तु अधिष्ठाने परिवर्तनं किमपि न भवति। अधिष्ठानस्य परिणामं विनैव कार्योत्पत्तिर्भवति चेत् विवर्तवादः इत्युच्यते। अधिष्ठानस्य परिणामं विनैव कार्योत्पत्तिर्भवति चेत् विवर्तवादः।
सत्यं ततः ततः परतः परतः भवति इत्युक्ते कारणकारणकारणदृष्ट्या ततः परतः गच्छामः यथा एवं तत्रैव स्थितिर्नास्ति इदानीम् उदाहरणान्तरेण तथा अग्रे गन्तुं शक्नुमः प्रथमं घटः इति घटस्य कारणं नैयायिकदृष्ट्या कपालद्वयं भवति कपालद्वयस्य कारणं कपालिकाचतुष्टयं भवति इत्यादि यद् कारणकारणं पश्यामः आत्यन्तिकदृष्ट्या अन्तिमं कारणं यद् भवति तद् परमकारणमित्युच्यते तद् ब्रह्म इति तदेव परमकारणदृष्ट्या अत्रापि पुस्तकादिषु पश्यामः आधुनिकभौतिकदृष्ट्या भौतिकज्ञानेन अपि एतत् सर्वं परमाणुभिः आटम्स् एव अस्ति इति वदन्ति इदानीं साक्षात् परमाणवः अत्र सन्ति इति न पश्यामः परमाणूनां नग्नचक्षुषा दर्शनमेव न भवति यन्त्रेण वा अन्यमाध्यमेन वा भवति किन्तु साक्षात् तु न भवति किन्तु अत्र किं पश्यामः पुस्तकं पश्यामः वा परमाणून् पश्यामः वा पुस्तकं पश्यामः किन्तु वस्तुतः परमाणवः एव अत्र सन्ति इति अस्माकं ज्ञानमपि अस्ति तथापि पुस्तकमेव पश्यामः पुस्तकज्ञानमेव भवति पुस्तकव्यवहारः एव प्रवर्तते एवमेव अत्रापि परमकारणदृष्ट्या तु सर्वं तु परमकारणं ब्रह्म भवति ईश्वरो वा भवति किन्तु तत्तद् कार्यकारणदृष्ट्या प्रक्रियादृष्ट्या भेदः दृश्यते इति सत्यं तत्र अत्यन्तं अत्र रोचकरूपेण एतद् वक्तुं शक्यते इत्युक्ते भवतः मतौ इदानीम् अस्ति गुणाः भिन्नाः सन्ति बहवः गुणाः सन्ति 24 गुणाः इति यदि वदन्ति अन्येषां तु इतोपि अधिकाः गुणाः सन्तु नाम गुणी इति यस्य गुणस्य यस्य गुणेन सम्बन्धः भवति स गुणी भवति गुणः अस्य अस्ति इति गुणी इति अत्र पश्यन्तु गुणाः यद्यपि बहवः सन्ति अस्माकं बुद्धौ किन्तु गुणिनं यथा गृह्णीमः जानीमः तथा एकत्वेन जानीमः इत्युक्ते दृष्टान्तं अन्यत् एकं स्वीकुर्मः बुद्धिमान् इति नाम बुद्धिमान् इत्यस्य को अर्थः सर्वे वयं बुद्धिमन्तः बुद्धिमान् इति नाम कस्य बुद्धिः अस्य अस्ति इति मधु प्रयुज्य बुद्धिमान् इति भवति इदानीं बुद्धिमान् गुणः वा गुणी वा गुणी अस्ति स्पष्टं बुद्धिमान् इति गुणी अस्ति बुद्धिमान् इति शब्दप्रयोगकाले प्रयोगकाले इति मास्तु बुद्धिमान् इति ज्ञानग्रहणकाले बुद्धेः बुद्धिमतः भेदः गृह्यते वा न वा गृह्यते वा विग्रहकाले तु दृश्यते बुद्धेः सम्बन्धः अनेन कृतः इत्यतः बुद्धिमान् इति बुद्धिः अन्यत्र अन्यत्र दृश्यते इति कारणतः अस्यापि सम्बन्धः बुद्धेः भवति इति किन्तु
बुद्धिमन्तं देवदत्तम् अहं जानामि इत्यस्मिन् काले देवदत्तः अन्यः अस्तु बुद्धिमन्तमिति विशेषणं कर्तुं तथा मया योजितं बुद्धिमन्तम् इत्युक्ते बुद्धिमत् शब्दस्य द्वितीय एकवचनमस्ति बुद्धिमन्तम् अहं पश्यामि मम बुद्धिमान् बुद्धिमत् देवदत्त दर्शन समये बुद्धिमन्तं देवदत्तमहं पश्यामि इति काले बुद्धेः देवदत्तस्य च भेदः न गृह्यते एव कुतः बुद्धिमन्तं पश्यामि अन्यथा तत्र ज्ञानभेदः भवेत् दोषः कः इत्युक्ते ज्ञानभेदः भवति यदि बुद्धिमन्तं देवदत्तं पश्यामि इत्युक्त्वा मया एतदपि उच्यते बुद्धिमपि पश्यामि देवदत्तमपि पश्यामि इति वक्तव्यं स्यात् बुद्धिमन्तं देवदत्तं जानामि इति वदनकाले एव कथनकाले एव मया एतदपि वक्तव्यं भवति देवदत्तस्य बुद्धिमपि जानामि देवदत्तमपि जानामि इति वक्तव्यं भवेत् तस्य अर्थः तथा भवेत् किन्तु तथा नास्ति पीतं वस्त्रं यदा पश्यामि किम् अहं पश्यामि पीतगुणान्वितं वस्त्रम् एकत्वेन पश्यामि तत्र पीतमपि पश्यामि वस्त्रमपि पश्यामि इति न एवमस्तु तत्र एकः विषयः ततः एव तस्मिन् ज्ञाने बुद्धिमन्तं देवदत्तं पश्यामि इति ज्ञाने यद्यपि बुद्धिः देवदत्तस्य विशेषणत्वेन गुणत्वेन वर्तते तथापि तद् ज्ञाने तादृशभेदः न गृह्यते तादृशभेदः प्रश्नकाले भवति प्रश्नकाले यथा बुद्धेः अन्यत्र अन्यत्र दर्शनात् सा बुद्धिः अत्र देवदत्तेऽपि आगता इति दृष्ट्या तत्र भेदं यदि कियती देवदत्तस्य बुद्धिः इति कश्चन पृच्छति चेत् अयं देवदत्तः बुद्धिमान् अस्ति कियती देवदत्तस्य बुद्धिः इति पृष्टे तदा वदामि यज्ञदत्तबुद्धेरपि अधिका बुद्धिरस्य अस्ति यज्ञदत्तः केवलं ऋग्वेदं जानाति अयं तु ऋग्वेदमपि जानाति सामवेदमपि जानाति यजुर्वेदमपि जानाति महान् पण्डितः इत्यतः महान् बुद्धिमान् अस्ति षडङ्गवेदवित् इत्यस्ति अत्र भेदः वर्तते किन्तु बुद्धिमन्तं जानामि इत्युक्ते बुद्धिमपि जानामि देवदत्तमपि जानाति इति पृथक्कृत्य नास्ति इत्यतः एव तद् काले तद् ज्ञाने अभेदः एव स्वीकरणीयः इति अस्तु अन्यः पूर्वदृष्टान्तमेव पुनः गृह्णीमः स्पष्टतायै इदानीं बुद्धिरिति नाम गुणः स गुणः कुत्र तिष्ठति आत्मनि तिष्ठति इति यदि वदन्ति किन्तु गुणः गुणत्वेन बुद्धिः नाम गुणः गुणत्वेन कुत्र तिष्ठति निराश्रया भवति अन्यत्र आत्मनः प्राणिनः सम्बन्धं विना अयं विषयः शास्त्रार्थविषयः बहु शास्त्रार्थं कर्तव्यम् अत्र यदेतु तथा नैच्छन्ति तथापि वदामि अतः एव गुणस्य पृथक्तया ज्ञानाभावात् एव स्वतन्त्रेण अयं मम संक्षेपेण मया उक्तः पूर्वमेव स्वातन्त्र्येण गुणस्य कुत्रापि ज्ञानाभावात् साश्रयमेव गुणः शास्त्रये एव गुणः भवति इति वक्तव्यमेव अतः बुद्धिः यद्यपि महती अस्ति महद् उपयोगाय भवति किन्तु बुद्धेः ज्ञानं स्वतन्त्रतया कुत्रापि न दृश्यते बुद्धिमन्तमेव पश्यामः गुणवन्तमेव पश्यामः एवं दृष्ट्या तद् ज्ञानकाले तथा वदामः किन्तु तद् ज्ञानात् पृथक् यदा चर्चां कुर्मः विग्रहवाक्यं कुर्मः इति अस्तु विग्रहवाक्यं यदा कुर्मः तथा तु बुद्धिं पृथक्कृत्य वदामः कुत इत्युक्ते देवदत्तस्य न केवलं बुद्धेः एव सम्बन्धः तस्य तु अन्यस्य गुणस्यापि सम्बन्धः अस्ति एवं चेत् तत्र पृथक्कृत्य वदामः अयम् अंशः समानः इति पृथक्कृत्य तथैव नारायण समयः अस्ति अन्यः कोऽपि न पृच्छति इति
हाँ हाँ hmm. Now you see, we have not stated that the buddhiman cannot go wrong. So we have not stated that. We have stated only that buddhiman is buddhiman. That's all. He can go wrong. This doesn't mean that buddhiman cannot go wrong. So he can go. That is there. Always it is there. सर्वबुद्धिमान् इति नास्ति कुत्रापि. सर्वज्ञानवान् सर्वबुद्धिमान् सर्वज्ञकल्पः इति नास्ति. सर्वं जानाति भूतभविष्यत् सर्वं जानाति तथा नास्ति. तथा वक्तुं शक्यते. अस्तु अन्यः निर्भयेन पृच्छन्तु. तथा यदि संशयः अस्ति चेत् पृच्छन्तु. यदि भवन्तः पृच्छन्ति चेदेव अहं ज्ञातुं शक्नोमि कथं भवन्तः स्वीकुर्वन्ति इति मम व्याख्यानं सर्वम्. अन्यथा कथं ज्ञास्यामः तद् ग्रहणं भवति वा न वा इति. अतः पृच्छन्तु. That we will discuss later, because that subject will come, because it's totally a different subject. Yeah. Satyam. विश्लेषणं कर्तव्यम्. अस्तु. असत्कार्यमिति ज्ञातं वा? कार्य उत्पत्तेः पूर्वं कार्यस्य प्रागभावमपि आवश्यकमिति नैयायिकाः वदन्ति. इत्युक्ते कार्य उत्पत्तेः कारणानि यानि भवन्ति तेषु एकं कारणं कार्यस्य प्रागभावमपि अस्ति. निमित्तकारणत्वेन तदपि भवति. अतः कार्यस्य उत्पत्तेः पूर्वं कार्यं नास्ति इत्येव वक्तव्यं तेषां मते. असत्कार्यवादे किं भवति? सत्कार्यवादे किं भवति? कार्य उत्पत्तेः पूर्वं कार्यं कारण आकारेण अथवा कारणरूपेण तिष्ठति इति सत्कार्यवादः. यथा मृत्तिकायाः घटस्य उत्पत्तिः. इदानीं वयं घटं पुरतः पश्यामः, समग्रं घटं पश्यामः इति अस्तु. उत्पत्तेः पूर्वम् अयं घटः कुत्र आसीत्? तत्र मृत्तिकायाम् आसीत् इति वक्तव्यम्. कुतः? मृत्तिकातः एव घटस्य उत्पत्तिर्दृश्यते, न तु जलात् अपि घटस्य उत्पत्तिर्दृश्यते. यदि मृत्तिकायां घटः नास्ति इत्येव वक्तव्यं चेत् किं वक्तुं शक्यते? तथैव जलेपि नास्ति. यथा मृत्तिकायां घटः नास्ति, जलेपि घटः नास्ति, एवं वायौ अपि घटः नास्ति. तत्र तत्र घटः नास्ति. घटस्य अभावत्वस्य सामान्यात् सतकरणात् इत्यादि एका कारिका अस्ति सांख्यकारिकायाम्. अतः तत्र तत्र घटस्य अभावः समानः. अभावस्य सामान्यमेव भवति. जले अभावः, स्थले अभावः, अन्यत्र अन्यत्र अभावः समानः. इदानीं भवन्तः अत्र उपविशन्ति. प्रकोष्ठे अभावः. एवमेव मार्गे अपि, राजमार्गे अपि, रोड् मध्ये अपि अभावः. पाकशालायामपि अभावः. सर्वत्र भवताम् अभावः. समानः वा भेदः अस्ति वा अभावस्य? कोऽपि भेदः नास्ति. सर्वत्र भवतः अभावः समानः एव इति वक्तव्यं. कुत्र अभावस्य विशेषणत्वेनैव ज्ञानं भवति. विशेषणं तत्र न भवति चेत् अभावः समानः एव भवति. अतः तदेव स्वीकृत्य वक्तुं शक्यते. यदि उत्पत्तेः पूर्वं घटस्य अभावः मृत्तिकायाम् अस्ति इति वदामः, स एव अभावः जलेपि अस्ति, अन्यत्रापि अस्ति. अभावस्य सामान्यम्. किन्तु जलात् घटस्य उत्पत्तिर्न दृश्यते. मृत्तिकातः एव, मृत्तिका परिष्कार अनन्तरमेव घटस्य उत्पत्तिर्भवति, न अन्येभ्यः कारणेभ्यः. अतः कथञ्चित् घटस्य
स्थितिः मृत्तिकायां घट उत्पत्तेः पूर्वम् अस्ति इत्येव ज्ञातव्यम् अस्माभिः बुद्धिमद्भिः इति तदा वक्तव्यं भवति। अतः तद्दृष्ट्या एवं भवति सत्कार्यवादः। कार्यं कारणरूपेण, तद् कारणरूपेण इत्युक्ते तत्र केवलं स्पष्टार्थं विवेकार्थम् उच्यते, किन्तु घटे यत् द्रव्यं भवति मृत्तिका, मृत्तिका परमाणवः, तेव परमाणवः तत्रापि पूर्वमपि आसीत्, तेव परमाणवः आकाररूपेण एव प्रकटिता भवन्ति, तदेव घट इति संज्ञां प्राप्यते, तदेव अस्ति। किन्तु इतोपि अधिकं स्पष्टं भवति यदा मूर्तिं पश्यामः, विग्रहादिकं पश्यामः, देवतामूर्तिः इत्यादिकं भवति, पाषाणात् जायते, विशेषकृष्णपाषाणादिकम् आनीय ततः मूर्ति निर्मीयते। तत्र किं करोति स शिल्पकारः, किं करोति मूर्तिकारः, स किं करोति, मूर्तिः तत्रैव अस्ति, स तत्र तं शिलाखण्डं दृष्ट्वा तत्र मूर्तिं पश्यति सः, अत्र मूर्तिरस्ति, अत्र शिरः, अत्र पादौ, अत्र हस्तौ इत्यादिकं सर्वं स्पष्टरूपेण पश्यति तस्मिन् शिलाखण्डे। अनन्तरं किं करोति, तद् सम्यक् रूपेण मूर्तिं तत्र दृष्ट्वा, स्पष्टतया दृष्ट्वा, यद् मूर्तेः आकारात् भिन्नं भवति, भिन्न अंशः यः भवति, तम् अंशं ततः अपसारणं तत्र शिल्पकार्येण निर्मार्जनं करोति। ततः किं वक्तव्यं, मूर्तिः तत्रैव आसीत्, तस्य अधिक अंशान् तस्य निष्कासनं कृत्वा ततः मूर्तिः प्रकटीभवति इति वक्तव्यम्। एकं दृष्टान्तं तदेव अस्ति। एवमेव साङ्ख्याः अन्यदपि दृष्टान्तम् एकं ते वदन्ति, बिले सर्पः प्रविष्टः इति। सर्पः कुत्र इदानीं न दृश्यते, स बिले प्रविष्टः, अन्तः प्रविष्टः वर्तते, काले स बहिरागच्छति, एवमेव कार्यम् अन्तःप्रविष्टं वर्तते, काले प्रयत्नेन बहिरागच्छति, प्रकटीभवति। एतद् सत्कार्यवादः इत्युच्यते। अतः वस्तुतः कार्यं नाम किमपि नास्ति इत्येव वक्तव्यं। कार्यकारण अन्यत्वन्यायः अत्र उच्यते। वस्तुतः वास्तविकदृष्ट्या अल्टिमेट्लि कार्यं नाम किमपि नास्ति, कारणमेव तत्तद् आकारं प्राप्य कार्यरूपेण व्यपदिश्यते व्यवहारकाले, प्रयोगाय भवति, उपयोगाय भवति। मृत्तिकां साक्षात् गृहीत्वा जल आनयन कार्यं न कर्तुं पारयामः, अतः मृत्तिकां परिवर्त्य किञ्चित् तत्र कार्यं कृत्वा अनन्तरं घटाकारेण परिणम्य जलम् आनयनादिकार्यं कुर्मः, एवमेव भवति एतावदेव। अतः वस्तुतः कारणमेव सदिति प्रकृतिरेव अस्ति इति। गुणानां सत्त्वरजस्तमोगुणानां साम्यावस्था प्रकृतिरित्युच्यते, तैः साम्यावस्था प्रकृतिरेव अस्ति। वेदान्ते तु तत्र प्रकृतिस्थाने ब्रह्म इति भवति, ब्रह्म एव कारणं जन्माद्यस्य यतः इत्यादि सूत्रेण ब्रह्म एव परमकारणं भवति, ब्रह्म एव तत्तदाकारेण दृश्यमानं वर्तते। वस्तुतः कार्यं सत् नास्ति, असदेव अस्ति इति सत्कार्यवादः। स्पष्टम्। सत्कार्यवादस्य भेदः इति नास्ति। विवर्त सत्कार्यवादे यदि कार्य उत्पत्तेः पूर्वमित्युच्यते, विवर्तवादेपि सत्कार्यवादः एव भवति। एवमेव सत्कार्यवादस्य सम्बन्धः तत्र भवति, किन्तु विवर्तवादः तत्र परिणामः भवति वा न वा भवति इति विषये। वस्तुतः कारणमेव यथा पश्यामः, कारणमेव पश्यामः, कार्यं न पश्यामः, कारणगुणान् एव पश्यामः, तदा कारणगुणाः एव सन्ति। तत्र कार्यं नाम
पृथक् किमपि नास्ति। घटे मृत्तिका अतिरेकेण किमस्ति? किमपि न लभ्यते। मृत्तिका अतिरेकेण गन्धः, रसः, स्पर्शः किमपि न लभ्यते। अतः मृत्तिका एव घटः इति। मृत्तिका इत्येव सत्यमिति छान्दोग्यस्मृतिरस्ति, तदेव सत्यमिति वदामः। अस्तु, समापयामः। अतः सायंकाले 3 वा, सायंकाले 3 चतुर्वादनपर्यन्तं भवति। तत्र सूत्रेषु प्रवेशं कुर्मः। 3 ॐ श्री गुरुभ्यो नमः। हरिः ॐ। नारायण।